ॐ स्त्रैं ताराया स्तम्भिनी देवी क्षोभिणी तथा हस्तिनी भ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो क्रमादेता शत्रुपक्षे नियोजिताः धारिता साघदेन्द्रेण सर्वशत्रूनिवारिणि स्तम्भिनी स्त्रैं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं भ्रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रूं सन्तापय सन्तापय संहारिणीं स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारजयद्विद्या त्रिसंधं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षयेन्दरम् अनघा विद्यजारक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपे ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीं उग्रताराय नीलसरस्वत्ते नमः इमं स्तवं धिया नो नित्यम् धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघदेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रीं स्त्रें मम शत्रुं मोहय मोहय जृम्भिनी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारयद्विद्या त्रिसन्धम् वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षेन्दरम् अनघा विद्वजारक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपेध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीम् उग्रताराजे, नीलसरस्वते नमः इमं स्तवं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं ताराया देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी संहारण्या पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघदेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिनी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय सौं संहारिणीं स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमां धारजयद्विद्या त्रिसन्धं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षेन्दरम् अनघा विद्वजारक्षा कृत्यायस्तु पठेत् सुधे मन्त्राक्षरमपे ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः रिम उग्रताराये नीलसरस्वते नमः इमं स्तवं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् नः कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ इति ॐ स्त्रैं ताराया देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी संहारण्या संहारण्यापितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघदेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रैं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रें मम शत्रुं क्षोभय क्षोभय मोहिनीस्त्रैं स्त्रें मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमां धारजयद्विद्या त्रिसंधं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्याप्रत्यङ्गिराह्येष्या सर्वतो रक्षयेन्दरम् अनघा विद्यजा रक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपे ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीं उग्रताराय नीलसरस्वत्ते नमः इमं स्तवं नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ इति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी रौद्री संहारण्यापितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघितेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनीस्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय सौं संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारजयद्विद्या त्रिसन्धम् वाप्यः पठेद स दुःखम् दुरितस्त्यक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराह्येष्या सर्वतो रक्षेन्दरम् अनघा विद्वजारक्षा प्रत्यायस्तु पठेत्सु मंत्ररमे ध्यान चिंतद नील सरस्वती अचिणन ना तरस्थ सर्विद्धय ह्रीं उग्रताराजे नीलसरस्वत्ते नमः इमं स्वं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जजमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात् सर्वत्र सुखमाप्नुयात् ॐ इति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघितेन्द्रेण सर्वशत्रूनिवारिणि स्तम्भिनी स्त्रैं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनीस्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं भ्रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रूं सन्तापय सन्तापय संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारजयद्विद्या त्रिसंधं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षयेन्दरम् अनघा विद्यजारक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपे ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीं उग्रताराय नीलसरस्वते नमः इमं स्तवं धिया नित्यं नित्यम् धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघितेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रीं स्त्रें मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं भ्रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारजयद्विद्या त्रिसन्धं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षेन्दरम् अनघा विद्वजारक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपेध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीम् उग्रताराजे नीलसरस्वते नमः इमं स्तवं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात् सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनीभ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघितेन्द्रेण सर्वशत्रूनिवारिणि स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय सौं संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमां धारजयद्विद्या त्रिसन्धं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षेन्दरम् अनघा विद्वजारक्षा कृत्यायस्तु पठेत् सुधे, मन्त्राक्षरमपे ध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरे नैव तस्यासन् करस्था सर्वसिद्धयः ह्रीं उग्रताराय नीलसरस्वत्ते नमः इमं स्तवं धेया नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयात् नः कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनी भ्रामिनी रौद्री पितारिणी स्त्रै शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघदेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रीं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रें मम शत्रुं क्षोभय क्षोभय मोहिनी स्त्रैं स्त्रें मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं भ्रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपद्भ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारयद्विद्या त्रिसन्धं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्दसंशजः रणे राजकुले दुर्गे महाभजे विपत्तिषु विद्याप्रत्यङ्गिराहेष्या सर्वतो रक्षयेन्दरम् अनघा विद्यजारक्षा कृत्यायस्तु पठेत् सुधि मन्त्राक्षरमपेध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीम् उग्रताराये नीलसरस्वत्ते नमः इमं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयाद सर्वत्र सुखमाप्नुयात् ॐ नमयति ॐ स्त्रैं तारायास्तम्भिनी देवी मोहिनी मोहिनीक्षोभिणी तथा हस्तिनी भ्रामिनी रौद्री पितारिणी स्त्रैं शक्तयो हष्टोक्रमादेता शत्रुपक्षे नियोजिताः धारिता साघितेन्द्रेण सर्वशत्रूनिवारिणी स्तम्भिनी स्त्रैं स्त्रीं मम शत्रुं स्तम्भय स्तम्भय क्षोभिनी स्त्रैं स्त्रीं मम शत्रुं क्षोभय क्षोभय मोहिनीस्त्रीं स्त्रीं मम शत्रुं मोहय मोहय जृम्भिणी स्त्रीं स्त्रीं मम शत्रुं जृम्भय जृम्भय भ्रां भ्रामी स्त्रीं स्त्रीं मम शत्रुं भ्रामय भ्रामय रौं रौद्रीं स्त्रीं स्त्रीं मम शत्रुं सन्तापय सन्तापय सौं संहारिणी स्त्रीं स्त्रीं मम शत्रुं संहारय संहारय तां तारिणीं स्त्रीं स्त्रीं सर्वपदभ्यः सर्वभूतेभ्यः सर्वत्र रक्ष रक्ष मां स्वाहा य इमाम् धारजयद्विद्या त्रिसन्धं वापि यः पठेद स दुःखम् दुरितस्तक्त्वा ह्यन्नाश्चत्रुन्नसंशजः रणे राजकुले दुर्गे महाभये विपत्तिषु विद्याप्रत्यङ्गिराह्येष्या सर्वतो रक्षेन्दरम् अनघा रक्षा कृत्यायस्तु पठेत् सुधे मन्त्राक्षरमपेध्यायन् चिन्तयेत् नीलसरस्वतीम् अचिरेणैव तस्यासन् करस्था सर्वसिद्धयः ह्रीं उग्रताराये नीलसरस्वत्ते नमः इमं स्वं धिया नो नित्यं धारेन्दरः सर्वतः सुखमाप्नोति सर्वत्र जयमाप्नुयाद न कापि भयमाप्नोति सर्वत्र सुखमाप्नुयात् सर्वत्र सुखमाप्नुयात् ॐ नमय ते